सदा गवेषयन् जगत्त्रयेषु वेदमातरं चिदात्मना कृतस्थितं समत्र चाद्यलब्धवान् उदस्तृगदमहोदयात् प्रणौमि भक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्णवम् सुहीनलोकपातिनि सतां कृपाति शोभते ह्यत्सुधां सुचक्षुषे क्षयाम्बमाद्यशं जनौ न वापि हीयते तवेषदीसि पालनेन नो भवाद्यदक्कुपुत्रता न भासते प्रसुहृदी नमामि मुक्तविद्रुमप्रतप्तहाटकासित वदातवन्नसुन्दरै षडर्दलोललोचनै सरोजशम्भबान्धव प्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्धसंमितै विराजमानविग्रहां सुरेशचापसप्रभां समस्तदेववन्दितां वराभयाङ्कुशान्वितैः कपालशूलशङ्खचक्र सारसद्वयी गुणाङ्कितैः करैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् अखण्डभावमण्डल प्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनां शुचीन्दुसूर्यविग्रहां शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभाम् पदद्वयानुकम्पित स्वशक्तिचक्रसेवितां परेशशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणी बभूव या महेशितुः विपत्रितादिभेदतोलतायमानविग्रह त्रयीश्वरी सदा तु सा जगज्जयाय जायताम् नमामि तन्मुखारविन्दपञ्चकं मलापहं गलैकनालकं सदा विकासि भक्तिसम्भवम् स्वभक्तहंससेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् भवानवेति दुस्सह स्मरादिदिग्धमानसं षडूर्विनिज्य पीडितं जनं दिधिर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूसरै सदा त्रिसंयमीश्वरी सुतास्तु सा सुखप्रदाहिनः त्रयी प्रसूस्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः निलिम्पनिम्नगामिषेण पाददौ च जञ्जलौ यदीयमागतं कीर्तितनोतु नः शिवन्तु सा स्वदम्भवञ्चिताखिलं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्कसेयदि कथं स्वपादिचिन्तनोद्धवैभवं नहीश्वरि यतोद्विचिन्तकं दयादृशेक्षसेन माजसम् अनेकदोषदूषिते स्वनिर्विवेचना सती स्वतन्त्रशक्तिरीश्वरी भवाधनाशकारिणी कृपामयीं दृशं विधाय सा स्वभक्तिपात्रितं स्वपत्कजे मधुव्रतं करोतु मामहर्निशम्
त्रिसन्ध्यमिष्टदैवतं सुकेशवास्यजं स्तवं स्मरन् हृदि दभावनो विधाय वेदमातरौ विधूय पापसञ्चयं वितीर्य कीर्तिमुत्तमाम् इह त्वमुत्र कैवलं पदं स याति निर्भयम् सदा गवेषयन् जगत्त्रयेषु वेदमातरं चिदात्मना कृतस्थितं समत्र चाद्यलब्धवान् उदस्तृगदमहोदयात् प्रणौमि भक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्णवम् सुहीनलोकपातिनि सतां कृपाति शोभते ह्यत्सुधां सुचक्षुषे क्षयाम्बमाज्यसं जनौ न वापि हीयते तवेषदीसि पालनेन नो भवाद्यदक्कुपुत्रता न भासते प्रसुहृदि नमामि मुक्तविद्रुमप्रतप्तहाटकासित वदातवर्णसुन्दरै षडर्दलोललोचनै सरोजशम्बबान्धव प्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्धसंमितै विराजमानविग्रहां सुरेशचापसप्रभां समस्तदेववन्दितां वराभयाङ्कुशान्वितैकपालशूलशङ्खचक्र सारसद्वयी गुणाङ्कितैकरैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् अखण्डभावमण्डल प्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनां शुचीन्दुसूर्यविग्रहां शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभाम् पदद्वयानुकम्पितस्वशक्तिचक्रसेवितां परेशशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणी बभूव या महेशितुः विपत्रितादिभेदतोलतायमानविग्रह त्रयीश्वरी सदा तु सा जगज्जयाय जायताम् नमामि तन्मुखारविन्दपञ्चकं मलापहं गलैकनालकं सदा विकासि भक्तिसम्भवम् स्वभक्तहंससेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् भवानवेति दुस्सह स्मरादिदिग्धमानसं षडूर्विनिज्य पीडितं जनं दिधिर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूसरै सदा त्रिसञ्जमीश्वरी सुतास्तु सा सुखप्रदाहिनः त्रयी प्रसूस्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः निलिम्पनिम्नगामिषेण पाददौ च जञ्जलौ यदीयमागतं कीर्तितनोतु नः शिवन्तु सा स्वदम्भवञ्चिताखिलं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्कसे यदि कथं स्वपादिचिन्तनोद्धवैभवं नहीश्वरि यतोद्विचिन्तकं दयादृशेक्षसेन माजसम्
अनेकदोषदूषिते स्वनिर्विवेचना सती स्वतन्त्रशक्तिरीश्वरी भवाधनाशकारिणी कृपामयीं दृशं विधाय सा स्वभक्तिपात्रितं स्वपत्कजे मधुव्रतं करोतु मामहर्निशम् त्रिसन्ध्यमिष्टदैवतं सुकेशवास्यजं स्तवं स्मरन् हृदि दभावनो विधाय वेदमातरौ विधूय पापसञ्चयं वितीर्य कीर्तिमुत्तमाम् इह त्वमुत्र कैवलं पदं स याति निर्भयम् सदा गवेषयन् जगत्त्रयेषु वेदमातरं चिदात्मना कृतस्थितं समत्र चाद्यलब्धवान् उदस्तृगदमहोदयात् प्रणौमि भक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्णवम् सुहीनलोकपातिनि सतां कृपाति शोभते ह्यत्सुधां सुचक्षुषे क्षयाम्बमाद्यशं जनौ न वापि हीयते तवेषदीसि पालनेन नो भवाद्यदक्कुपुत्रता न भासते प्रसुहृदि नमामि मुक्तविद्रुमप्रतप्तहाटकासित वदातवर्णसुन्दरै षडर्दलोललोचनै सरोजशम्भबान्धव प्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्धसंमितै विराजमानविग्रहं सुरेशचापसप्रभां समस्तदेववन्दितां वराभयाङ्कुशान्वितैकपालशूलशङ्खचक्र सारसद्वयी गुणाङ्कितैकरैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् अखण्डभावमण्डल प्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनां शुचीन्दुसूर्यविग्रहां शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभाम् पदद्वयानुकम्पित स्वशक्तिचक्रसेवितां परेशशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणी बभूव या महेशितुः विपत्रितादिभेदतोलतायमानविग्रह त्रयीश्वरी सदा तु सा जगज्जयाय जायताम् नमामि तन्मुखारविन्दपञ्चकं मलापहं गलैकनालकं सदा विकासि भक्तिसम्भवम् स्वभक्तहंससेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् भवानवेति दुस्सह स्मरादिदिग्धमानसं षडूर्विनिज्य पीडितं जनं दिधिर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूसरै सदा त्रिसंयमीश्वरी सुतास्तु सा सुखप्रदाहिनः त्रयी प्रसूस्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः निलिम्पनिम्नगामिषेण पाददौ च जञ्जलौ यदीयमागतं कीर्तितनोतु न शिवन्तु सा
स्वदम्भवञ्चिताखिलं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्कसेयदि कथं स्वपादिचिन्तनोऽथ वैभवं नहीश्वरि यतोद्वृचिन्तकं दयादृशेक्षसेन माजसम् अनेकदोषदूषिते स्वनिर्विवेचना सती स्वतन्त्रशक्तिरीश्वरि भवाधनाशकारिणि कृपामयीं दृशं विधाय सा स्वभक्तिपात्रितं स्वपत्कजे मधुव्रतं करोतु मामहर्निशम् त्रिसन्ध्यमिष्टदैवतं सुकेशवास्यजं स्तवं स्मरन् हृदि दभावनो विधाय वेदमातरं विधूय पापसञ्चयं वितीर्य कीर्तिमुत्तमाम् इह त्वमुत्र कैवलं पदं शयाति निर्भयम् सदा गवेषयन् जगत्त्रयेषु वेदमातरं चिदात्मनाकृतस्थितं समत्र चाद्यलब्धवान् उदस्तृगदमहोदयात् प्रणौमि भक्तिनौकया सुदस्तरं द्रुतं तितीर्षुरापदर्णवम् सुहीनलोकपातिनि सतां कृपाति शोभते ह्यत्सुधां सुचक्षुषे क्षयाम्बमाज्यशं जनौ न वापि हीयते तवेषदीशि पालनेन नो भवाद्यदक्कुपुत्रता न भासते प्रसुहृदि नमामि मुक्तविद्रुमप्रतप्तहाटकासित वदातवर्णसुन्दरै षडर्दलोललोचनै सरोजशम्भबान्धव प्रतप्तपावकप्रभैः किरीटरत्नरञ्जितैः सुधांशुकण्डमण्डितैः मुखैर्दशार्धसंमितै विराजमानविग्रहां सुरेशचापसप्रभां समस्तदेववन्दितां वराभयाङ्कुशान्वितैकपालशूलशङ्खचक्र सारसद्वयी गुणाङ्कितैकरैर्विराजिताम् भवद्रुमस्य मूलतां गतां मुनीन्द्रवन्दिताम् अखण्डभावमण्डलप्रकाशकारिणीं शिवा समस्तदेवतामयीं समस्तसिद्धिदयनीं पूर्वरूपविग्रहां सरस्वतीं भवार्तिहाम् शुचीन्दुसूर्यलोचनां शुचीन्दुसूर्यविग्रहां शुचीन्दुसूर्यसङ्गमस्वभावशालिनीं शुभाम् पदद्वयानुकम्पितस्वशक्तिचक्रसेवितां परेशशक्तिमुत्तमां भजे त्रिलोकसुन्दरी महामहेश्वरी जगद्विसर्गसुस्थितक्षय स्वतन्त्रता शरीरिणी बभूवया महेशितुः विपत्रितादिभेदतोलतायमानविग्रह त्रयीश्वरी सदा तु सा जगज्जयाय जायताम् नमामि तन्मुखारविन्दपञ्चकं मलापहं गलैकनालकं सदा विकासि भक्तिसम्भवम् स्वभक्तहंससेवितं शुचीन्दुपद्मबन्धव प्रतीकभूतविग्रहागता हि यत्र पञ्चताम् भवानवेति दुस्सह स्मरादिदिग्धमानसं षडूर्विनिज्य पीडितं जनं दिदीर्षमानसं श्रुतिध्वनिस्फुरन्मुखारविन्दभूसरै सदा त्रिसंयमीश्वरी सुतास्तु सा सुखप्रदाहिनः
त्रयी प्रसु स्वदृष्टिपातधूतभक्तकल्मष समैर्जुनैर्नुता मुदा स्ववर्णधर्मभेदतः निलिम्प निम्नगामिषेण पाददौ च जञ्जलं यदीयमागतं कीर्तितनोतु न शिवन्तु सा स्वदम्भवञ्चिताखिलं कुभोगसक्तमानसं सदा शुचिं कुमार्गगं शठं च शङ्कसे यदि कथं स्वपादिचिन्तनोद्धवैभवं न हीश्वरि यतोद्वृचिन्तकं दयादृशेक्षसेन माजसम् अनेकदोषदूषिते स्वनिर्विवेचना सती स्वतन्त्रशक्तिरीश्वरी भवाधनाशकारिणी कृपामयीं दृशं विधाय सा स्वभक्तिपात्रितं स्वपत्कजे मधुव्रतं करोतु मामहर्निशम् त्रिसन्ध्यमिष्टदैवतं सुकेशवास्यजं स्तवं स्मरन् हृदि दभावनो विधाय वेदमातरं विधूय पापसञ्चयं वितीर्य कीर्तिमुत्तमाम् इह त्वमुत्र कैवलं पदं स याति निर्भयम् इति श्रीमहागायत्री लीलास्तुति सम्पूर्णम्।